अस्य श्री भगवतो देवदेवोत्तमस्य श्रीमदखिलाण्डकोटि ब्रह्माण्डनायकस्य देवदेवस्य जगत्कुटुम्बिनः जगद्रक्षणार्थं लीलयावतीर्णस्य श्रीभूसमेत भूवराह स्वामिः कृपया एवं श्री गोदारङ्गनाथ स्वामिः कृपया अस्य भक्तस्य यजमानस्य गोत्रोद्भवस्य नामधेयस्य विपर्ल रामानुज गोत्रोद्भवस्य जूपल्ली रामेश्वरराव नामधेयस्य श्रीकुमारी नाम्न्याः सकुटुम्बानां पैडिपाल गोत्रोद्भवस्य कल्ला स्वामी नामधेयस्य नारायणो नामधेयस्य सीता भवानी नामधेयस्य लिखितमणि स्वामी नामधेयस्य ऋत्विकराव नामधेयस्य सुब्बाराव नामधेयस्य धनश्री लक्ष्मी नाम्न्याः लक्ष्मीन्द्राणी नामधेयस्य स्वामीनारायण नामधेयस्य सहकुटुम्बानां आर्कुल्ल रामानुज गोत्रोद्भवस्य अर्षवल्ली रामो नामधेयस्य प्रशान्ती नाम्न्याः भवानी शंकर नामधेयस्य रूपेक्ष दीप्ति नाम्न्याः सरोजिनी नामधेयस्य अन्नपूर्णा नाम्न्याः सहकुटुम्बानां वसिष्ठ गोत्रोद्भवस्य विनोद कुमार नामधेयस्य अम्बिका नाम्न्याः नागराजेन्द्र नामधेयस्य स्वाती नाम्न्याः श्री लक्ष्मी जननी नामधेयस्य आदित्य कृष्ण नामधेयस्य सहकुटुम्बानां कोडिगल्ल गोत्रोद्भवस्य देवसानी शिवशंकररेड्डी नामधेयस्य साई चरिता नाम्न्याः ईशानी रेड्डी नामधेयस्य सहकुटुम्बानां मण्डुल्ल गोत्रोद्भवस्य गत्रा नामधेयस्य प्रशान्ती नामधेयस्य शंकिता नाम्न्याः विपाल गोत्रोद्भवस्य